श्री परमात्मने नमः। श्री भगवानुवाच अथ पंचादशाध्यायः ऊर्ध्वमूलमधः शाखामश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधस्रोध्वं प्रसिता तस्य शाखा गुणा प्रविर्धा विषया प्रभाला अधस्तमूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्ये तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा असर्थमेनं सुविरूढमूला मत्सङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः त्वमेव ताद्धं पुरुषं प्रबध्ये यतः प्रवृत्ति प्रतिदा पुराणी निर्माणमोहाजितसङ्कदोषा अध्यात्मनित्या विनिर्लिप्तकामः द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गैः गच्छन्तमूढा पदमं भयं तत् न तत् भासयते सूर्यो न शशाङ्को न पावकः यद् गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः दष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनस्साय विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्तात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रामसि यच्चाग्नो तत्तेजो वृद्धिमामकं कामाविश्य भूतानि धारयाम्यहमोजसा कुशलामि सौषधी सर्व सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्त पचाम्यन्नं चतुर्विधं सर्वस्यताहं हृदि सन्निविष्टो मतः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेदो वेदान्तकृद्वेदविदेव चाहं स्वभीमौ पुरुषौ लोके सरक्षाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेति स्यादितः यो लोकत्रयमाविश्य विवर्तव्य ईश्वरः यस्माक्षरमतीतोऽहमत्यरादपि चोत्तमः अतो मिश्रो लोकभेदेस्त प्रतितः पुरुषोत्तमः यो मामेव वशं मूढो जानाति पुरुषोत्तमः स सर्वविद् भजति मां सर्वभावेन भारतः इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् प्रकृतिशास्त्रे भारतः।